ॐ श्री गणेशाय नमः। अथ श्री नवग्रह पीडाहरस्तोत्रम्। ग्रहाणां दिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणी स सुधामूर्तिः सुधागात्र सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजां जगतां भयकृत्सदा वृष्टिदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महादुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते ततः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः दीर्घचारप्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखिः। अनेकरूपवर्णैश्च शतशोत्थसहस्रशः उत्पातरूपी जगतां पीडां हरतु मे तमः। ग्रहराज्यं प्रयच्छन्ति ग्रहराज्यहरन्ति च ग्रहेषु व्यापितं सर्वं त्रैलोक्यं सचराचरः। इति श्री नवग्रह पीडाहरस्तोत्रं सम्पूर्णम्।